गणाधिपतये नमः। श्रीमहासरस्वती नमः। गुरुब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ॐ आदिज्ञानकेशवाय नमः। नारायणाय नमः। ओम माधवाय नमः। ओम गोविंदाय नमः। ओम विष्णवे नमः। ओम मधुसूदनाय नमः। ओम जगन्नाथाय नमः। ओम वामनाय नमः। ओम श्रीधराय नमः। ऋषिकेशाय नमः। उत्तराधाय नमः। दामोदराय नमः। शंकरगणाय नमः। वासुदेवाय नमः। प्रद्युम्नाय नमः। अनिरुद्धाय नमः। पुरुषोत्तमाय नमः। अधोक्षजाय नमः। नारसिंहाय नमः। अच्युताय नमः। जनार्दनाय नमः। उपेन्द्राय नमः। हरये नमः। हरे कृष्णाय नमः। हरे कृष्ण परब्रह्मणे नमो नमः। उत्तिष्ठन्तो भूतविषायाहेते भूम्वर्गाहेते शाम्रोधेन ब्रह्म कर्म समारभवं भूः वं भवः वं सुवः वं महः वं जनः वं तवः वं सत्यं दुष्टवितुर्वरेण्यमृगो देवस्य धीमहि यो नः प्रचोदयात् ओमापोज्योतिरसमृतं ब्रह्मभूर्भुवस्वरं मम विकोटे जमानस्य वार्त दुर्दक्षयद्वारा श्रीपरमेश्वरं तस्य परमेश्वरप्रीत्यर्थं शुभाभ्यां शुभशोभने मुहूर्ते श्रीमहाविष्णुराज्ञया भक्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्दीने भारतवर्षे ऋषिखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्याः ईशानप्रदेशे कृष्णा गोदावरीर्मध्यप्रदेशे जमानस्य लक्ष्मीनिवासगृहे समस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधस्मिन्नवर्तमानव्यवहारिक चांद्रमानिना श्री पराभवनाम संवत्सरे उत्तरायणे वसंत ऋतौ चैत्रमासे शुक्लपक्षे प्रतिपत्यां वासरः वासरस्तु शुभवासरे बृहस्पतिवासरे नववासरे नवनक्षत्रे नवयोगे नवकरणये मंगलविषये शुभतिथौ श्रीमान् श्रीमतः गौतमस्य कौशिकगौतमस्य रामशास्त्रनामधेयस्य धर्मपत्नीसमेतस्य साकुटुम्बानाम् आयुरारोग्य ऐश्वर्य अभोद्यर्थं विच्छिन्नो वासनाज्ञापनः संदास्ये ओम धर्मपदవి తీసుకొని పడమర నుంచి తూర్పుకి 2 సార్లు దక్షిణ నుంచి ఉత్తరానికి 2 సార్లు ओम यत्र अग्निस्ताप्यते तत्र स्वेदधनुर्जूर्णेन प्रादेशमात्रं चतुरस्त्रस्तर्विलङ्कल्पयित्वा द्वाभ्यां दर्भाभ्यां लिख्य प्राचीपूर्वसमस्तं दक्षिण अक्षतुలు నిలువు प्राचीपूर्वसमस्तं दक्षिण आरम्भमार्गे कर्पूरं నిలువు అది ఉన్న పల్లెవన ఉందో వెలిగించడానికి यत्र अग्निस्ताप्यते प्रादेशमात्रं चतुरस्त्रस्तर्विलङ्कल्पयित्वा द्वाभ्यां दर्भाभ्यां लिख्य राजेवरोदक्षमस्तं दक्षिणारम्भमाणिकेदादेजेवरक्षणस्करपस्यारम्भमाणिके अवाक्करवक्षुदाय वन्दं वक्षुजले वोक्षणदोषेषु प्राक्वयवन्ननतदाचकद्वायदावयेचारिवरस्तराणां भूर्भवस्वरोमति इत्यग्नं प्रतिष्ठाप्य भूर्भवस्वरा तमिळु नाना भूर्भुवस्वरमित्यग्नं प्रतिष्ठाप्य भूर्भुवस्वरं भूर्भुवस्वरं चत्वारि खण्डात्रयोस्य पादाद्वे सप्तहस्तासो अस्य दधावद्धवृषभोर्वरवीति महोदेवोच्चाङ्गाभिवेशा सप्तहस्तचतुष्षष्टसप्तजिह्वा विशेषः द्रपात्रसन्नवदनस्वकासीनस्य स्मृतः स्वाहां दक्षिणे पार्श्वे देवीं मामे स्वधां तदा बिभ्रदक्षिण हस्तैस्तो शक्तिमन्नं सुचन्द्रमं तोमरं विजनं वामेर्गतपात्रं ददारयन् मेषारूढङ्गिटाबद्धं गौरवर्णं महोजसं दोमद्विजं दोहिताक्षं दत्ताच्च सर्वकामभम् आत्माभिमुखमासीनमेवं त्यागेतदाशनं येष हि देव प्रतिशोन सर्वः पूर्वो हि जातः स गर्भे अन्तः स विजायमानतिरिक्ष्यमाणः मृत्युमुखः आतिष्ठति विश्वतोमुखः प्राङ्मुखाग्नये मम अभिमुखो भव सुमुखो भव सुप्रसन्नो भव वरदो भव यदोक्तया विग्रहाण ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वदक्षिणपाददक्षिणदिग्बलसमूह्य अग्नितलं धृत्य ओम अग्नये नमः हुतवहाय नमः हुतासने नमः कृष्णवर्पणे नमः देवमुखाय नमः सप्तजिह्वाय नमः वैश्वानराय नमः जातवेदसे नमः दर्भैर्यज्ञं रागादक्षिणमग्निं परसृणादि पुरस्ताद् दक्षिणतः पुरस्ताद् दक्षिणतः पश्चात् उत्तरतः उत्तरतः
प्राग्निं प्रागुत्रादर्भान्तस्तेर्य दन्दनिञ्चपात्राणि प्रेणितिदर्याच स्थाव्यो प्रोक्ष्णस्रवावेति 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 अडुग पौडरादि इटु प्रोक्ष्णस्रवावेति समोसाग्रोदो दर्भोरादेशमात्रो पवित्रे कृत्वात्रं काष्ठं वान्तर्धाया च नक्तेन नखेन अपोपस्पृश्य पवित्रेण पात्राणि प्रोक्ष्य पवित्रेण पात्राणि प्रोक्ष्य पवित्रेण पात्राणि प्रोक्ष्य प्रोक्षणपात्रमादाय अक्षरोदकैः पूरयित्वा उत्तानहस्तयोः रङ्गुष्ठोपनिष्ठकाभ्यां विग्रहे गृहीत्वा प्राचे स्थिरत्पूजा प्राचे स्थिरत्पूजा सपवित्रेण पान्नापात्राणि प्रोक्ष्य आज्यस्थालीमाधाय आज्यं विलाप्य आज्यन्निनय्य उदीचोङ्गारान् निरोह्य उदीचोङ्गारान् निरोह्य ते शृङ्गारे स्वाद्यमदिश्य जलतात्रिणेनाधोगामिन्या दीप्त्य आज्ये प्रतिफलीकृत्य अङ्गुष्ठपरमात्रे धर्माग्रे अंगुष्ठपरमात्रे दर्भाग्रे विच्छिद्य काल्चि उदीचोङ्गारान् निरुह्य आज्यपात्र दलतात्रिणेनाधोगामिन्या आज्ये प्रतिफलीकृत्य दर्भाग्रे तनवन्तर्ध्य वृक्षाद्य उपस्पृश्य प्रक्षाल्य प्रत्यस्य మళ్ళా దర్భపుల్లు తీసుకొని నీళ్ళలో నుంచి ఆ తర్వాత మొక్క చేసి నీళ్ళలో ఉంచి బట్టగద్ది ఆ నేతిలో వేసేసి నీళ్ళలో ఉంచి బట్టగద్దు తుంచరా తుంచకుండా తుంచిన తర్వాత నీళ్ళలో అద్ది బట్టగద్ది నేతిలో వేసేది पवित्र ग्रंथ्यं विस्रस्य दांట్లో ఉన్న పవిత్ర తీసేసి పవిత్ర గ్రంథం విస్రस्य ప్రక్షాళ్య దానిలో ఉంచు ప్రక్షాళ్య దపరణలో ఉంచు ప్రక్షాళ్య భాగ్రమగ్నో పవిత్ర అనుప్రహరతి దాంట్లో వేసేసి మళ్ళీ 2 దర్భలు తీసుకో अनुप्रहरते पवित्र ग्रंथमे सस्य प्रक्षाले प्रक्षराग्रवोत्तर पवित्र अनुप्रहरते सुक्षुवाग्नो चारण दर्భ తీసుకొని నేను దపరం చేసి ఈ రెండు దపరం అదే రెండాగు పట్టుకొని చుట్టి ప్రాగ్నోగ్న ప్రహరతే సుక్షువాగ్న ప్రత్యా దర్భైగ్య సంరజ్య దర్భై సంరజ్య पुनः प्रत्यप्य श्रोमोत्तरदोधाय श्रोमोत्तरदोधाय दर्भानद्यस्वर्गस्पर्शाग्नो प्रहरति आदितेन मन्यस्व आदितेन मन्यस्व आदितेन मन्यस्व नवदेन मन्यस्व दरस्पदेन मन्यस्व देव प्रसुवा एकं द्वे त्रीणि